శ్రీ గురుభ్యో నమః ఈ రోజు మనం శ్రీ విష్ణు సహస్రనామ స్తోత్రంలోని ధ్యాన శ్లోకాలను నేర్చుకుందాం మొదటి శ్లోకం క్షీరోదన్వత్ క్షీరోదన్వత్ ప్రదేశే ప్రదేశే సుచిమణి సుచిమణి విలసత్ విలసత్ సైకతే సైకతే మౌక్తికానాం మౌక్తికానాం माला माला क्लुप्तासनस्था आसनस्थ क्लुप्त आसनस्थ स्फटिका मणि स्फटिका मणि निभैर निभैर मौक्ति कैर मौक्ति कैर मण्डितांगह मण्डितांगह सुभ्रै्रभ्रै सुभ्रै्रभ्रै रदभ्रै रदभ्रै उपरि विरचितै ऊपरी वृक्षितर मुक्ता मुक्ता पियूषा वर्षई ही आनंदीना आनंदीना पुनियत पुनियत दरिनालीना दरिनालीना गदा गदा संख्या पानिर संख्या पानिर संख्या पानिर संख्या पानिर मुकुन्दः मुकुन्दः क्षीरोदन्वत्प्रदेशे क्षीरोदन्वत्प्रदेशे सुचिमणिविलसत् सुचिमणिविलसत् विलसत् शुचिमणि विलसत् सैकते मौक्तिकानां सैकते मौक्तिकानां माला क्लुप्तासनस्थ माला क्लुप्तासनस्थ स्फटिकमणिनिभैर् फटिक मणिभ मौक्तिर्ौक्ति के मंडितांग मंडितांग शुभ्रैरभ्रैरद्रैर् सुभ्रैरभ्रैरद्रैर्परी विरचितैर्परी विरचितैर् मुक्तपीयूष वर्ष मुक्तपीयूष वर्ष आनंदीन पुनिया पुनियागदा शङ्खपाणिर्मुकुन्दः शङ्खपाणिर्मुकुन्दः क्षीरोदन्वत् प्रदेशे शुचिमणि विलसत् सैकते मौक्तिकानाम् क्षीरोदन्वत् प्रदेशे शुचि मणिविलसत्सैकते मौक्तिकानाम् माला क्लुप्तासनस्थस्फटिक मणिनिभैर्मौक्तिकैर्मण्डिताङ्गः माला क्लुप्तासनस्थस्फटिक मणिनिभैर्मौक्तिकैर्मण्डिताङ्गः सुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दीनः पुनियादरि नलिनगदा शिङ्खपाणिर्मुकुन्दः आनन्दिनः पुनियादरि क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानाम् माला क्लुप्तासनस्थस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरिविरचितैर्मुक्तपीयूषवर्षैः आनन्दिनः पुनीयादरि नलिनगदा शङ्खपाणिर्मुकुन्दः ीरोगन्वत्प्रदेशे शुचि मणिविलसत् सैकते मौक्तिकानाम् माला क्लुप्तासनस्थस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दीनः पुणीयादरिणीनगदा सिंहपाणिर्मुकुन्दः रेन्दव श्लोकं भूःपादौ भूःपादौ यस्य नाभिर् यस्य नाभिर् वियदसुर वियदसुर नीलश्चन्द्र नीलश्चन्द्र सूर्यौ च नेत्रे सूर्यौ च नेत्रे कर्णवास कर्णावास शिरोद्यौः शिरोद्यौ मुखमपि मुखमपि दहनो दहनो यस्य यस्य वास्तेयमब्धिः वास्तेयमब्धिः अन्तस्थं यस्य अन्तस्थं यस्य विश्वं विश्वं सुरनर सुरनर खगो भोगि खगगो भोगि गन्धर्वदैत्यैः गन्धर्वदैत्यैः चित्रम् चित्रम् रं रम्यतेतम् रम् रम्यते तम् त्रिभुवनवपुषम् त्रिभुवनवपुषम् विष्णुमीशम् विष्णुमीशम् नमामि नमामि भूः पादौ यस्य नाभिर् भूः पादौ यस्य नाभिर् वियदसुरनिलश्चन्द्रसूर्यौ च नेत्रे वियदसुरनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावासशिरोद्यौ कर्णावास मुखमपि दहनो यस्य वास्तेयमब्धिः मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तस्थं यस्य विश्वम् अन्तस्थं यस्य विश्वम् सुरनरखगो भोगि गन्धर्व दैत्यैः भोगि गन्धर्व चित्रं रं रम्यते तम् चित्रं रं रम्यते तम् त्रिभुवनवपुषं विष्णुमीशं नमामि त्रिभुवनवपुषं विष्णुमीशं नमामि भोः पादौ यस्य नाभिर्वियद सुरनिलश्चन्द्र सूर्यौ च नेत्रे भोः पादौ यस्य नाभिर्वियदसुरनिलश्चन्द्र च नेत्रे कर्णावासाशिरो द्यौर्मुखमपि दहनो यस्य वास्तेयमब्धिः कर्णावासशिरो द्योर्मुखमपि दहनो यस्य वा अन्तस्थं यस्य विश्वं सुरनरखगो भोगि गन्धर्वदैत्यैः अन्तस्थं यस्य विश्वं सुरनरखगो भोगि गन्धर्वदैत्यैः चित्रं रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि चित्रं रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय भूः पादौ यस्य नाभिर्व्यदसुरनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावासाः शिरोद्यौर्मुखमपि दहनो यस्य वा स्तेयमब्धिः अन्तस्थम् यस्य विश्वम् सुरनरखगो भोगि गन्धर्वदैत्यैः चित्रम् रं रम्यते तम् त्रिभुवनवपुषम् विष्णुमीशम् नमामि यस्य नाभिर्वियद च नेत्रे कर्णावासाशिरो द्योर्मुखमपि दहनो यस्य वा स्तेयमब्धिः अन्तस्थम् यस्य विश्वम् सुरनरखगो भोगि गन्धर्वदेत्यैः चित्रम् रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि ॐ नमो भगवते वासुदेवाय ॐ नमो भगवते वासुदेवाय मूढो श्लोकम् शान्ताकारम् शान्ताकारम् भुजगशयनम् भुजगशयनम् पद्मनाभम् पद्मनाभम् सुरेशम् सुरेशम् विस्वाधारम् विस्वाधारम् गगनसदृशं गगनसदृशम् मेघवर्णम् मेघवर्णम् सुभाङ्गम् शुभाङ्गम् लक्ष्मीकान्तम् लक्ष्मीकान्तम् कमलनयनम् कमलनयनम् योगिहृद् योगिहृद् ध्यानगम्यम् ध्यानगम्यम् वन्दे विष्णुम् वन्दे विष्णुम् भवभयहरम् भवभयहरम् सर्वलोकैकनाथम् सर्वलोकैकनाधम् शन्ताकारम् भुजगसयनम् शान्ताकारम् भुजगसयनम् पद्मनाभं सुरेशम् पद्मनाभं सुरेशम् विश्वाधारम् गगनसदृशम् विश्वाधारम् गगनसदृशम् मेघवर्णम् शुभाङ्गम् मेघवर्णम् शुभाङ्गम् लक्ष्मीकान्तम् कमलनयनम् लक्ष्मीकान्तम् कमलनयनम् योगिहृद्यानगम्यम् योगिहृद्यानगम्यम् वन्दे विष्णुम् भवभयहरम् वन्दे विष्णुम् भवभयहरम् सर्वलोकैकनाथम् सर्वलोकैकनाधम् शन्ताकारम् भुजगशयनम् पद्मनाभम् सुरेशम् शन्ताकारम् भुजगशयनम् पद्मनाभम् सुरेशम् विश्वाधारम् गगनसदृशम् मेघवर्णम् शुभाङ्गम् विश्वाधारम् गगनसदृशम् मेघवर्णम् शुभाङ्गम् लक्ष्मीकान्तम् कमलनयनम् योगिहृद्यानगम्यम् लक्ष्मीकान्तम् कमलनयनम् योगिहृद्यानगम्यम् वन्दे विष्णुम् भवभयहरम् सर्वलोकैकनाथम् वन्दे विष्णुम् भवभयहरम् सर्वलोकैकनाथम् शान्ताकारम् भुजगशयनम् पद्मनाभम् सुरेशम् विश्वाधारम् गगनसदृशम् मेघवर्णम् शुभाङ्गम् लक्ष्मीकान्तम् कमलनयनम् योगिहृद्यानगम्यम् वन्दे विष्णुम् भवभयहरम् सर्वलोकैकनाथम् शान्ताकारम्भुजगशयनम् पद्मनाभम् सुरेशम् विस्वाधारम् गगनसदृशम् मेघवर्णम् शुभाङ्गम् लक्ष्मीकान्तम् कमलनयनम् योगि వందే ఈ శ్లోకంలో కొన్ని చోట్ల విశ్వాధారమని కొన్ని చోట్ల విశ్వాకారమని ఉంటుంది ఏదైనా చదవచ్చు విశ్వాకారమైన విశ్వాధారమైన విశ్వానికి ఆధారమైన వాడు విశ్వమే ఆకారముగా కలిగిన వాడు అని దీని అర్థం నాలుగవ శ్లోకం మేఘశ్యామం मेघस्यामम् मेघ्यामम् पीतकौसेयवासम् पीतकौशेयवासं पीतकौसेयवासम् पीतकौसेयवासं श्रीवत्साङ्कम् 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 कौस्तुभोद् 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 भासिताङ्गम् भासिताङ्गम् पुण्योपेतम् पुण्योपेतम् पुण्डरीकायताक्षम् पुण्डरीकायताक्षम् विष्णुं वन्दे विष्णुं वन्दे सर्वलोकैकनाथम् सर्वलोकैकनाथम् मेघस्यामम् पीतकौसेयवासम् मेघ्यामम् पीतकौसेयवासम् श्रीवत्साङ्कं कौस्तुबोद्भासिताङ्गम् श्रीवत्साङ्कं कौस्तुबोद्भासिताङ्गम् पुण्योपेतम् पुण्डरीकायताक्षम् पुण्योपेतम् पुण्डरीकायताक्षम् विष्णुं वन्दे सर्वलोकैकनाथम् विष्णुं वन्दे सर्वलोकैकनाथम् मेघस्यामं पीतकौशेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गम् मेघस्यामं पीतकौशेयवासम् श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गम् पुण्योपेतम् पुण्डरीकायताक्षम् विष्णुं वन्दे सर्वलोकैकनाथम् पुण्योपेतम् पुण्डरीकायताक्षम् विष्णुं वन्दे सर्वलोकैकनाथम् मेघश्यामम् पीतकौसेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गम् पुण्योपेतम् पुण्डरीकायताक्षम् विष्णुं वन्दे सर्वलोकैकनाथम् मेघस्यामं पीतकौशेयवासम् श्रीवत्साङ्कम् कौस्तुबोल्भासिताङ्गम् पुण्योपेतम् पुण्डरीकायताक्षम् विष्णुं वन्दे सर्वलोकैकनाथम् ऐदौ श्लोकम् नाम नम सम आदि भूताय आदि आदिभूताय भूभृते भूभृते अनेक अनेक रूपा रूपा विष्णव विष्णवे विष्णवे प्रभ विष्णवे नमः समस्त भूता नमः समस्तभूतानाम् आदिभूताय भूभृते आदिभूताय भूभृते अनेकरूपरूपाय अनेकरूपरूपाय विष्णवे प्रभ विष्णवे विष्णवे प्रभ विष्णवे नमः भूभृते नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभ विष्णवे अनेकरूपरूपाय विष्णवे प्रभ विष्णवे नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभ विष्णवे नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभ विष्णवे ॐ नमो विष्णवे प्रभ ॐ नमो विष्णवे प्रभ विष्णवे आरो श्लोकम् सशेङ्खचक्रम् सङ्खचक्रम् सकिरीटकुण्डलम् सकिरीटकुण्डलम् सपीतवस्त्रम् सपीतवस्त्रम् सरसीरुहेक्षणम् सरसीरुहेक्षणम् सहारवक्षस्थल क्ष स्थल शोभि शोभि कौस्तुभ कौस्तुभ नमा विष्णु नमा विष्णु शिसा चतुर्भुज शिसा चतुर्भुज सशंखचक्रम सकीट कुंडलम सशंख सपीत वस्त्रम् सरसीरुहेक्षणम् सपीतवस्त्रं सरसीरुहेक्षणम् सहारवक्षस्थलशोभि कौस्तुभम् सहारवक्षस्थलशोभि कौस्तुभम् नमामि विष्णुम् शिरसा चतुर्भुजम् नमामि विष्णुम् शिरसा चतुर्भुजम् सशङ्खचक्रम् सकिरीटकुण्डलम् सपीतवस्त्रं सरसीरुहेक्षणम् सशङ्खचक्रं सकिरीटकुण्डलम् स पीतवस्त्रं सरसीरुहेक्षणम् सहारवक्षस्थलशोभि कौस्तुभम् नमामि विष्णुं शिरसा चतुर्भुजम् सहारवक्षस्थलशोभिकौस्तुभम् नमामि विष्णुं शिरसा चतुर्भुजम् सशङ्खचक्रं सकिरीटकुण्डलम् सपीतवस्त्रं सरसीरुहेक्षणम् सहारवक्षस्थलशोभि कौस्तुभम् नमामि विष्णुं शिरसा चतुर्भुजम् स शङ्खचक्रं सकिरीटकुण्डलम् सपीतवस्त्रं सरसीरुहेक्षणम् सहारवक्षस्तलशोभि कौस्तुभम् नमामि विष्णुम् शिरसा चतुर्भुजम् तरुति श्लोकम् छायायाम् छायायाम् पारिजातस्य पारिजातस्य हेमसिंहासनोपरि हेमसिंहासनोपरि आसीनमम्बुदस्याम आसीनमम्बुदस्याम आसीनमम्बुदश्यामम् आसीनमम्बुदश्यामम् आयताक्षमलङ्कृतम् आयताक्षमलङ्कृतम् छायायाम् पारिजातस्य हेमसिंहासनोपरि सिंहासनोपरि पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदस्याममायताक्षमलङ्कृतम् आसीनमम्बुदस्याममायताक्षमलङ्कृतम् छायायाम् पारिजातस्य हेमसिंहासनोपरि सिंहासनोपरि आसीनमम्बुदस्याम छायायाम् पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदस्याममायताक्षमलङ्कृतम् चन्द्राननम् चन्द्राननम् चतुर्बाहुम् चतुर्बाहुम् श्रीवत्साङ्कित श्रीवत्साङ्कित वक्षसम् वक्षसम् रुक्मिणी रुक्मिणी सत्यभामाभ्याम् सत्यभामाभ्याम् सहितम् सहितम् कृष्णमाश्रिए कृष्णमाश्रिए चंद्राननम चतुर्बाहुम चंद्राननम चतुर्बाहुम श्रीवत् सांकित वक्षसम श्रीवत् सांकित वक्षसम रुक्मिणी सत्यभामाभ्याम रुक्मिणी सत्यभामाभ्याम सहितम कृष्णमाश्रिए सहितम कृष्णमाश्रिए चन्द्राननम् चतुर्बाहुम् श्रीवत्साङ्कितवक्षसम् रुक्मिणी सत्यभामाभ्याम् सहितम् कृष्णमाश्रये चन्द्राननम् चतुर्बाहुम् रुक्मिणी सत्यभामाभ्याम् सहितम् कृष्णमाश्रये छायायाम् पारिजातस्य हेम सिंहासनोपरि आसीनमम्बुदस्याममायताक्षमलङ्कृतम् चन्द्राननम् चतुर्बाहुम् श्रीवत्साङ्कितवक्षसम् रुक्मिणी सत्यभामाभ्याम् सहितम् कृष्णमाश्रये छायायाम् पारिजातस्य हेमसिंहासनोपरि आसीनमम् बुधश्याममायताक्षमलङ्कृतम् चन्द्राननम् चतुर्बाहुम् श्रीवत् साङ्कितवक्षसम् रुक्मिणी सत्यभामार्याम् सहितम् कृष्णमाश्रये क्षीरोदन्वत्प्रदेशे सुचिमणि विलसत् मौक्तिकानाम् माला क्लुप्तासनस्थस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपरिविरचितैर्मुक्तपीयूषवर्षैः आनन्दीनः शङ्खपाणिर्मुकुन्दः भूः पादौ यस्य नाभिर्वियदसुरनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावासाः शिरोद्योर्मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तस्थं यस्य विश्वं भोगि गन्धर्वदैत्यैः चित्रं रं रं यते त्रिभुवनवपुषं विष्णुमीशं नमामि ॐ नमो भगवते वासुदेवाय शान्ताकारम् भुजगशयनम् पद्मनाभं सुरेशम् धारम् गगनसदृशम् मेघवर्णम् शुभाङ्गम् लक्ष्मीकान्तम् कमलनयनम् योगिहृद्यानगम्यम् वन्दे विष्णुम् भवभयहरम् सर्वलोकैकनाथम् मेघश्यामम् पीतकौसेयवासम् श्रीवत्साङ्कम् कौस्तुबोद्भासिताङ्गम् पुण्योपेतम् पुण्डरीकायताक्षम् विष्णुं वन्दे सर्वलोकैकनाथं नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसिरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् छायायाम् पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदस्याममायताक्षमलम् कृतम् चन्द्राननम् चतुर्बाहुम् श्रीवत्साङ्कितवक्षसम् रुक्मिणी सत्यभामाभ्याम् सहितम् कृष्णमाश्रये यदक्षरपदभ्रष्टम् मात्रा तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलम् परस्मै नारायणा समर्पयामि स्वस्ति प्रजाभ्य परिपालयन्तां न्यायेन मार्गेण महीमहिषाः गोब्राह्मणेभ्यः शुभमस्तु नित्यं लोकाः समस्ताः सुखिनो भवन्तु समस्तसन्मङ्गलानि सन्तु ॐ शान्तिः वासुदेव